वासुदेवाय। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते श्रीगोपालचूडामणि हुल्लेनास्ति स्वस्तरुणीकराग्रविगलत् कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलम् स्रस्तनिबद्धनी विबिलसत् गोपीसहस्रावृतं हस्तन्यस्तनतापवर्गमखिलो दारं किशोराकृति। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। अथ चतुर्दशोऽध्यायः श्री एकादशस्कन्धः अथ चतुर्दशोऽध्यायः। उद्धव उवाच वदन्ति कृष्णश्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यमताहो एकमुख्यता भवतोदारतस्वामिन् भक्तियोगो नपेक्षितः निरस्य सर्वतः सङ्गं येन त्वय्याविषेन्मनः। श्रीभगवानुवाच कालेन नष्टा प्रलये वाणीयं वेदसंहिता मयादौ ब्रह्मणे प्रोक्ता धर्मो यस्यां मदात्मकः तेन प्रोक्ता च पुत्राय मनवे पूर्वजाय सा ततो भृग्वादयो गृह्णन् सप्तब्रह्ममहर्षयः तेभ्यः पितृभ्यस्तत्पुत्रा देवदानवगुह्यकाः मनुष्या सिद्धगन्धर्वा सविद्याधरचारणाः किं देवा न किन्नरा नागारक्षः किं पुरुषादयः बहव्यस्तेषां प्रकृतयः रजसत्त्वतमो भुव याभिर्भूतानि विद्यन्ते भूतानां मतयस्तथा यथा प्रकृति सर्वेषां चित्रावाचः स्रवन्तिः एवं प्रकृतिवैचित्र्याद् विद्यन्ते मतयो नृणां पारम्पर्येण केषाञ्चित् पाखण्डमतयो परे मन्मायामोहितधियः पुरुषाः पुरुषर्षभ श्रेयो वदन्तनेकान्तं यथा कर्म यथा रुचि धर्मम् एके यशश्चान्ये कामं सत्यं दमं शमम् अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागभोजनं केचिद्यज्ञतपोदानं व्रतानि नियमान् आद्यन्त्यवन्त एवेषां लोकाः कर्मविनिर्मिताः दुःखोदर्कास्तमोनिष्ठा क्षुद्रानन्दा स्वचार्पिता मय्यर्पितात्मनः सभ्य निरपेक्षस्य सर्वतः मयात्मना सुखं यत्तत् कुतः स्याद् विषयात्मनाम् अकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः मया सन्तुष्टमनसः सर्वाः सुखमया दिशः न पारमेष्ठ्यं न महेन्द्रधिष्ण्यं न सार्वभौमं न रसाधिपत्यं नियोगसिद्धिरपुनर्भवं वा मय्यर्पितात्मेच्छतिवद्मिनान्यत् न तथा मे प्रियतमात्मयोनिर्न शङ्करः न च शङ्कर्षणो न श्रीनैवात्मा च यथा भवान् निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यं पूययेत्यङ्घ्रिरेणुभिः निष्किञ्चना मय्यनुरक्तचेतसा शान्ता महान्तोऽखिलजीववत्सला कामेरिना लब्धधियो जशन्ति यत् तन्नैरपेक्षं न विदुः सुखं मम बाध्यमानोऽपि मद्भक्तो विषयैरजितेन्द्रियः प्रायः प्रगल्भया भक्त्या विषयेनाभिभूयते यथाग्निः सुसमृद्धार्ची करोत्येधांसि भस्मसात् तथा मद्विषया भक्तिरुद्धवैनांसि कृत्स्नशः न साधयति मां योगो न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागो यथा भक्तिर्ममोर्जिता भक्त्याहमेकयाग्राह्य श्रद्धयात्मा प्रियः सतां भक्तिः पुनातिमन्निष्ठा स्वपाकानपि सम्भवात् धर्मः सत्यदयोपेतो विद्या वा तपसान्विता मदभक्त्यापेतमात्मानं न सम्यक् प्रपुनातिः कथं विना रोमहर्षं द्रवता चेतसा विनानन्दाश्रुकलया शुद्धेद्भक्त्या विनाशयः वाग्गद्गदा द्रवते यश्च चत्यं रुदत्तभीक्षणं हसति क्वचनेच्च विरज्योद्गायति नृत्यते च मद्भक्तियुक्तो भवनं पुनाति यथाग्निना हेममलं जहातीध्यमयात्मं पुनः स्वं भजते च रूपम् आत्मा च कर्मानुशयं विधूय मद्भक्तियोगेन भजत्यथो मां
यथा यथात्मा परिमृज्यते सो मत्पुण्यगाथा श्रवणाभिधानै तथा तथा पश्यति वस्तु सूक्ष्मं चक्षुर्यथैवाञ्जनसंप्रयुक्तं विषयान् ध्यायतश्चित्तं विषयेषु विसज्जते मामनुस्मरतश्चित्तं मय्यैव प्रविलीयते तस्मादसदविध्यानं यथा स्वप्नमनोरथं हित्वा मयि समाधत्स्व मनोमद्भावभावितं स्त्रीणां स्त्रीसंज्ञानां सङ्गं त्यक्त्वा दूरत आत्मवान् क्षेमे विविक्त आसीनश्चिन्तयेन्मामतन्त्रितः न तथाश्च भवेत् क्लेशो बन्धश्चान्यप्रसङ्गतः योऽसित्सङ्गाद् यथा पुंसो यथा तत्सङ्गसङ्गतः श्रीयुद्धोवाच यथा त्वामरविन्दाक्ष यादृशं वा यदात्मकं ध्यायेन् मुमुक्षुरे तन्मे ध्यानं त्वं वक्तुमर्हसि श्रीभगवानुवाच समासीन आसीनः समकायो यथा सुखं हस्त्वावत्सङ्गाधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गं पूरकुम्भकरे चकै विपर्ययेणापि शनैरभ्यसेन्यर्जितेन्द्रियः हृद्यविच्छिन्नमोङ्कारं घण्टानादं विसोर्णवत् प्राणेनोदीर्य तत्राथ पुनः संवेशयेत् स्वरम् एवं प्रणवसंयुक्तं प्राणमेव समभ्यसेत् देशकृत्वस्त्रे श्रवणम् आसादार्वाग्जतानिलः यत्पुण्डरीकमन्तः स्थम् ऊर्ध्वनालमधोमुखं ध्यात्वोर्ध्वमुखं निद्रम् अष्टभद्रं सकर्णिकम् कर्णिकायां न्यसेत् सूर्यसोमाग्नेनोत्तरोत्तमं बह्निमध्ये स्मरेद्रूपं ममेतध्यानमङ्गलं समं प्रशान्तं सुखं दीर्घचारुचतुर्भुजं सुचारुसुन्दरग्रीवं सुखबोलं शुचिस्मितं समानकर्णविन्यस्तस्फुरन्मकरकुण्डलं हेमाम्बरं घनश्यामं श्रीवत्सश्रीनिकेतनं शङ्खचक्रगदापद्मवनमालाविभूषितं नूपुरे विलसत्पादं कौस्तुभप्रभयायुतं जमत्किरीटकटककटिसूत्राङ्गदायुतं सर्वाङ्गसुन्दरं यद्यं प्रसाद सुमुखे क्षणं सुकुमारमपि ध्यायेत् सर्वाङ्गेषु मनोदधत् इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्यतन्मनः बुद्ध्या सारथिनाधीरः प्रणयेन्मयि सर्वतः तत्सर्वव्यापकं चित्तम् आकृष्य एकत्र धारयेत् नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखं तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा वदारोहो न किञ्चिदपि चिन्तयेत् एवं समाहितमतिर्म आत्मेवात्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषु संयुतं ध्यानेनेत्थं सुतीव्रेण यञ्जतो योगिनो मनः संज्ञास्यत्यासु निर्वाणं द्रव्यज्ञानक्रियाभ्रमः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्दशोऽध्यायः श्री राधा कृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय पञ्चदशोऽध्यायः श्रीभगवानुवाच जितेन्द्रियस्य युक्तस्य जितश्वासस्य योगिनः मयि धारयतिश्चेत उपतिष्ठन्ति सिद्धयः उद्धवोवाच कया धारणया काश्वित कथं सिद्धिरच्युत कति वा सिद्धयो ब्रूहि योगिनां सिद्धितो भवान् श्रीभगवानुवाच सद्योष्टादशप्रोक्ता धारणा योगपारगै तासामष्टो मत्प्रधाना दशैव गुणहेतवः अणिमा महिमा मत्तिर्लघिमा प्राप्तिरिन्द्रिये प्राकाम्यं श्रुतदृष्टेषु शक्तिप्रेषणमीशता गुणेषु संगवसता यत्कामस्तवदश्यति एतामे सद्यः सौम्यष्टावोत्पत्तिकामताः अनुर्ममत्वं देहेऽस्मिन् दूरश्रवणदर्शनं मनोजवः कामरूपं परकाय प्रवेशनं स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनं यथा सङ्कल्पसंसिद्धे राज्ञः प्रतिहता गतिः त्रिकालज्ञत्यमद्वन्द्वं परचत्ताद्दिवज्ञता अग्न्यर्घ्यां वशादीनां प्रतिष्ठं भूपराजयः एतश्चोद्देशतः प्रोक्ता योगधारणसिद्ध्या या धारणया या स्यात् यथा भाष्यानिबोध मे भूतसूक्ष्मात्मनि मयि तन्मात्रं धारयेन्मनः अणिमानमवाप्नोति तन्मात्रोपासको मम महत्यात्मन्मयि परे यथा संस्थं मनोदधत् महिमानमवाप्नोति भूतानां च पृथक् पृथक् परमाणुमये चित्तं भूतानां मयिरञ्जनं कालसूक्ष्मार्थतां योगी लघिमानमवाप्नुयात् धारयन्मयि हन्तत्वे मनोवैकारिकेऽखिलं सर्वेन्द्रियाणामात्मत्वं प्राप्तिं प्राप्नोति मन्मनाः महत्यात्मनि यः सूत्रे धारयेन्मयि मानसं प्राकाम्यं पारमेष्ठं ये विन्दते व्यक्तजन्मनः
विष्णोत्रधीश्वरे चित्तं धारयेत् कालविग्रहे स ईशित्वमाप्नोति क्षेत्रक्षेत्रज्ञचोदनां नारायणे तुरीयाख्ये भगवत्शब्दशब्दिते मनोमय्या ददद्योगी मद्धर्मावशतामियात् निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्द प्राप्नोति यत्र कामो वसीयते श्वेतद्वीपपतो चित्तं शुद्धे धर्ममये मयि धारयत् श्वेतदां यथा याति षडुमिर्रहितो नरः मय्याकाशात् मणिप्राणे मनसा घोषमद्वहन् तत्रोपलब्ध्वा भूतानाम् अंशो वाचः शृणोत्यसौ चक्षुस्त्वष्टरि संयोज्य स्त्वष्टारमपि चक्षुषि मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मनोमयी सुसंयोज्य देहं तदनुवायुना मद्धारणानुभावेन तत्रात्मा यत्र वै मनः यदा मनोपाधाय यद् यद् रूपं बभूषति तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः परकायं विसंसिद्ध आत्मानं तत्र भावयेत् पिण्डं हित्वा वशेत् प्राणो वायुभूत षडङ्गृवत् भाष्ण्यापीड्यपदं प्राणं निदुरकण्ठमूर्धसु आरोप्य ब्रह्मरन्ध्रेण ब्रह्मणि त्वत्सृजेत्तनं विहर्ष्यन् सुरा क्रीडे मत्सं सत्त्वं विभावयेत् विमानेनोपतिष्ठन्ति सत्त्ववृत्तिसुरस्त्रियः यथा सङ्कल्पयेत् बुद्ध्या यदा वा मत्परपमान् मयि सत्ये मनो युञ्जस्तथा तत्समुपास्नुते यो वे मद्भावमापन्न ईषु तुर्वशतोपमान् कुतश्चिन्नं विहन्येत तस्य च आज्ञा यथा मम मदभक्त्या शुद्धसत्त्वस्य योगिनो धारणाविदः तस्य त्रैकालिकी बुद्धिर्जन्म मृत्योपबृंहता अज्ञादिभिर्न हन्येत मुनिर्योगमयं वपो मद्योगश्रान्तचित्तस्य यादसामुदकं यथा मद्विभूतिरविध्यायन् श्रीवत्सास्त्रविभूषिताः ध्वजातपत्रव्यजने स भवेद पराजितः उपासकस्य मामेवं योगधारणया मुने सद्यपूर्वकथिता उपतिष्ठन्ति शेषतः जितेन्द्रियस्य दान्तस्य जितश्वासात्मनो मुने मद्धारणां धारयत्कास्य सिद्धि सुदुर्लभाः अन्तरायान् वदन्त्येता युञ्जत योगमत्तमं मया सम्पद्यमानस्य कालक्षपणहेतवः जन्मौषधितपो मन्त्रैर्यावतीरिह सिद्धयः योगेनाप्नोति ता सर्वान् नान्यर्योगगतिं व्रजेत् सर्वासामपि सिद्धीनां हेतुपतिरयं प्रभो अहं योगस्य साङ्ख्यस्य धर्मस्य ब्रह्मवादिनाम् अहम् आत्मान्तरो बाह्यो अनावृतः सर्वदेहिनां यथा भूतानि भूतेषु बहिरन्तः स्वयं तथा जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पंचदशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय षोडशोऽध्यायोद्धवाच त्वं ब्रह्म परमं साक्षात् अनाद्यन्तमपावृतं सर्वेषां विभावानां त्राणस्थित्यप्योद्भवः उच्चावचेषु भूतेषु दुर्गेयमकृतात्मव्युपासते त्वां भगवन् याथा तथ्येन ब्राह्मणा येषु येषु च भावेषु भक्त्या त्वां परमर्षयोपासीन प्रपद्यन्ते संसिद्धिं तद्वदस्व मे गूढश्चरसि भूतात्मा भूतानां भूतभावना न त्वां पश्यन्ति भूतानि पश्यन्तं मोहितानि ते याकाश्च भूमौ दिविवेरसाया विभूतये दिक्षु महाविभूते तामय्यमाख्यायनुभावितास्ते नमामि ते तीर्थपदाङ्घ्रिपद्मं। श्रीभगवानुवाच एवमेतदहं पृष्टः प्रश्नं प्रश्नविदाम्बरा ये युत्सुनाविनशने सपत्नेरर्जुनेन वै ज्ञात्वा ज्ञातिपदं गरिहम् अधर्मं राज्यहेतुकं ततो निवृत्तहन्ताहं हतोऽयमिति लौकिकः सतदा पुरुषव्याघ्रो युक्त्या मे प्रतिबोधितः अभ्यभाषत् मामेवं यथा त्वं रणमर्धनि अहमात्मोद्भवामीशां भूतानां सुहृदीश्वर अहं सर्वाणि भूतानि तेषां स्थित्योद्भवावयः अहं गतिर्गतिर्मता कालः कलयतामहं गुणानां चाप्यहं साम्यं गुणेन्योत्पत्तिको गुणः गुणिनामप्यहं सूत्रं महतां च महानहं सूक्ष्माणामप्यहं जीवो दुर्जायानमहं मनः हिरण्यगर्भो वेदानां मन्त्राणां प्रणवस्त्रिवत् अक्षराणामकारोऽस्मि पादानि छन्दसामहम् इन्द्रोऽहं सर्वदेवानां वसूनामस्मि हव्यवाट् आदित्यानामहं विष्णुरुद्राणां नीललोहितः ब्रह्मर्षीणां भृगुरहं राजर्षीणामहं मनो देवर्षीणां नारदोऽहं हविर्धान्यस्मि धेनुषु सिद्धेश्वराणां कपिलः सुपर्णोऽहं पदतॄणां प्रजापतीनां दक्षोऽहं पितॄणामहमर्यमा मां विद्युद्दैत्यानां प्रह्लादमसुरेश्वरं सोमं नक्षत्रौषधीनां धनेशं यक्षरक्षसां ऐरावतं गजेन्द्राणां यादसां वरुणं प्रभुं तपतां द्युमतां सूर्यं मनुष्याणां च भूपतिम् उच्चैश्रवास्तुरङ्गाणां धातुर्नामस्मि काञ्चनं यमः संयमतां चाहं सर्पाणामस्मि वासुकी नागेन्द्राणामनन्तोऽहं मृगेन्द्रशृङ्गदर्शनाम् आश्वामाणामहं तुर्यो वर्णानां प्रथमो नघ तीर्था
तीर्थानां स्रोतसां गंगा समुद्रः तरसामहम् आयुधानां धनुरहं त्रिपुरग्नो धनुस्मतां धिष्ण्यानामस्म्यहं मेरुर्गहनानां हिमालयः वनस्पतीनाम् अश्वत्थम् औषधीनामहं यवः पुरोदशां वसिष्ठोऽहं ब्रह्मिष्ठानां बृहस्पतिः स्कन्दोऽहं सर्वसैन्यानामग्रण्यां भगवानजः यज्ञानां ब्रह्मयज्ञोऽयं व्रतानामभिहिंसनं वायुग्निर्क्याम्बोभागात्मा शुचीनामप्यहं शुचिः योगानामात्मसंरोधो मन्त्रोऽस्मि विजिगीषताम् आन्वीक्षकी कौशलानां विकल्पख्यातिवादिनां स्त्रीणां तु शतरूपाहं पुंसां स्वायंभुवो मनोः नारायणो मुनीनां च कुमारो ब्रह्मचारिणां धर्माणामस्मि सन्न्यासः क्षेमाणामवहिर्मति गुह्यानां सुनृतं मौनं मिथुनानामजस्त्वहं संवत्सरोऽस्मि निमिषा मृदूनां मधुमाधवो मासानां मार्गशीर्षोऽहं नक्षत्राणां तथा विजित् अहं युगानां चकृतं धीराणां देवलोसितः द्वैपायनोऽस्मि व्यासानां कवीनां काव्यात्मवान् वासुदेवो भगवतां त्वं तु भागवतेष्वहं किं पुरुषाणां हनुमान् विद्याध्राणां सुदर्शनः रत्नानां पद्मरागोऽस्मि पद्मकोशः सुपेशकां कुशोऽस्मि दर्वजातीनां गव्यमाज्यं हवेष्वं व्यवसायनामहं लक्ष्मीकतवानां छलग्रह तितिक्षास्मि तितिक्षूणां सत्त्वं सत्त्ववतामहम् ओजःसहो बलवतां कर्माहं विद्युसात्वतां सात्वतां नवमूर्तीनाम् इदमूर्तिरहं परा विश्वावसु पूर्वचित्तिर्गन्धर्वाप्सरसामहं भूधराणामहं स्थैर्यं गन्धमात्रमहं भवः अपामरसश्च परमस्तेजिष्ठानां विभावसुः प्रभासूर्येन्दुताराणां शब्दोऽहं नभसः परा ब्रह्मण्यानां बलिरहं वीराणाम् अमर्जन भूतानां सतिरुत्पत्तिरहं वै प्रतिसंक्रमं गत्युक्तोत्सर्गोपादानाम् आनन्दस्पर्शलक्षणम् आस्वादश्रुत्यवघ्राणम् अहं सर्वेन्द्रियेन्द्रियं पृथिवी वायुराकाश आपज्योतिरहं बर्हान् विकारपुरुषोऽव्यक्तं रजः सत्त्वं तमः परम् अहमेतत्प्रसङ्ख्यानं ज्ञानं तत्त्वविनिश्चयः महेश्वरेण जीवेन गुणेन गुणिना विना सर्वात्मनापि सर्वेण न भावो विद्यते क्वचित् संख्यानं परमाणूनां कालेन क्रियते मया न तथा मे विभूतीनां सृजतोऽण्डानि कोटिशः तेजश्रीकीर्तिरैश्वर्यं ह्रीस्त्यागः सौभगं भगः वीर्यं तितिक्षा विज्ञानं यत्र यत्र समेशकः एतास्ते कीर्तिता सर्वा सङ्गेपेण विभूतयः मनोविकारा एवेते यथा वाचा विधीयते वाचं यच्च मनो यच्च प्राणान् यच्छेन्द्रियाणि च आत्मानमात्मना यच्च न भूयः कल्पसे ध्वने यो वै वाङ्मनसि सम्यक् संयच्छन् ध्यायति तस्य व्रतं तपोदानं स्रवत्यामघटामवत् तस्मान् मनोवचः प्राणान् यच्छेन्मत्परायणः मदभक्तियुक्त्या बुद्ध्या तथा परिसमाप्यते जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे षोडशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्नहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओम नमो भगवते वासुदेवाय सप्तदशोऽध्यायः उद्धववाच यस्त्वया भेदः पूर्वं धर्मस्त्वद्भक्तिलक्षणा वर्णाश्रमाचारवतां सर्वेषां द्वैपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्णां भवेत् स्वधर्मेणारविन्दाक्ष तत्समाख्यातुमर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन अंशरूपेण ब्रह्मणेभ्यात्माधव स इदानीं सुमहता कालेनामित्रकर्षण न प्रायो भवितामर्त्य लोके प्रागनुशासितः वक्ता कर्ता विधानान्यो धर्मस्याच तदेव भुवि सभायमवैरिञ्चां यत्र मूर्तिधरा कला कर्ता विद्रा प्रवक्ता च भवता मधुसूदन त्यक्ते महितले देव विनष्टं क प्रवक्षति तत्त्वं न सर्वधर्मज्ञ धर्मस्तद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो श्रीशुकवाच इत्थं स्वभृदेत्यमुखेन पृष्ट स भगवान् हरि प्रीतक्षेमाय मर्त्यानां धर्मानाः सनातनान् श्रीभगवानुवाच धर्म एष तवो प्रश्नो नैश्रेयसकरो नृणां वर्णाश्रमाचारवतां तमुद्भवनबोध मे आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृत्यकृत्या प्रजाजात्या तस्मात् कृतयुगं विदो भेदः प्रणव एवाग्रे धर्मोऽयं वृषरूपधृक् उपासते तपोनिष्ठा हंसं वा मुक्तकिल्बिषाः त्रेतामुखे महाभाग प्राणान् मे हृदयात्रये विद्याप्रादुर्भूतस्य अहमासं त्रिपन्मुख विप्रक्षत्रिय भट्शूद्रा मुखबाहोरुपादजा वैराजात् पुरुषाज्जाता स य आत्माचारलक्षणा गृहाश्रमो जघनतो ब्रह्मचर्यं मृदो मम भक्षस्थानाद्वनो वा वने वासो न्यासः शीर्षाणि संस्थितः वर्णानामाश्रमाणां च जन्मभूयनुसारिणी आसन् प्रकृतयोनिनां नीचोत्तमोत्तमाः
शमोदमस्तभः शौचं सन्तोषक्षान्तिरार्जवं मद्भक्तिश्च दया सत्यं ब्रह्म प्रकृतिस्तु मा तेजोबलं तदेशौर्यं तिदिक्षोदार्यमध्यमः स्थैर्यं ब्रह्मण्यतेश्वर्यं क्षत्रप्रकृतिस्तु मा आस्तिक्यं दाननिष्ठा च अदम्भो ब्रह्मसेवनम् आतुष्टेरर्थोपचयैर्वेश्यप्रकृतयस्तु मा शुश्रूषणं द्विजगवां देवानां चाप्यमायया तत्र लब्धेन सन्तोष शूद्रप्रकृतिस्तु मा अशौचमनृतं स्थेयं नास्तिक्यं शुष्कविग्रह कामक्रोधश्च तस्वस्य स्वभावन्तवशायिनाम् अहिंसा सत्यमस्तेयम् अकामक्रोधलोभता भूयप्रियहितेहा च धर्मोऽयं सार्ववर्णिकः द्वितीयं प्राप्य नर्व्याज व्याजन्मोपनयनं द्विजः वसङ्गुरुकुलेदान्तो ब्रह्माधीत चाहुतः मेखलाजिनदण्डाक्ष ब्रह्मसूत्रकमण्डलोन् जटिलोधौत तद्वासो रक्तपीठकुशान्दधत् स्नानभोजनहोमेषु जपोच्चारे च वाग्वितः नच्छन्द्यान्यकरोमाणि कक्षो बस्तगतान्यपि नेतो नावकिरे जातु ब्रह्मव्रतधरः स्वयम् अवकीर्णेव गायुहाप्सु यथा शस्त्रपतिं जपेत् अग्न्यर्घ्याचार्य गो विप्र गुरुवृद्धसुरात् शुचिः समाहितोपासीत सन्धे च एतवाग्जुपन् आचार्यं मां विजानीयान्नावमन्येत कर्हि चेत् नमर्थ्यपद्य सूयेत सर्वदेवमयो गुरुः सायं प्रातृपानीय वैक्षं तस्मै निवेदयेत् यच्चान्यदप्यनुज्ञातमुपयुञ्जीत संयत शुश्रूषमाण आचार्यं सदोपासीत नीचवत् यानशय्यासनस्थाने नातिदूरे गताञ्जलिः एवं वृत्तो गुरुकुले वसेद् भोगविवर्जिता विद्यासमाप्यते यावद् बिभ्रद्भृतमखण्डितं यद्यशोछन्दसावलोकमारोक्ष्यन् ब्रह्मविष्टपं गुरुवे विन्यसेद्देहं स्वाध्यायार्थं बृहद्भृतः अग्नौ गुरवात्मनि च सर्वभूतेषु मां परम् आपृथग्धीरुपासीत ब्रह्मवर्चस्वकल्मषः स्त्रीणां निरीक्षणस्पर्श संलाभक्षविलनादकं प्राणिनो मिथुनीभूता न गृहस्थोऽग्रतस्त्यजेत् शौचमाचमनं स्नानं सन्ध्योपासनमार्जवं तीर्थसेवा जपोस्पृश्या भक्ष्या सम्भाष्यवर्जयं सर्वाश्रमप्रयुक्तोऽयं नियमः कुलनन्दना मद्भावः सर्वभूतेषु मनोवाक्याय संयमः एवं बृहद्व्रतधरो ब्रह्मणोऽग्निरिवज्ज्वलन् मद्भक्तस्तीव्रतपसा दग्धकर्माशयो मलः अथानन्तरमावेक्षन् यथा जज्ञासदागमः गुरुवे दक्षिणां दत्त्वा स्नायात् गुरुवनुमोदितः गृहं वनं वोपविशेत् प्रव्रजेद्वा द्विजोत्तमः आश्रमादाश्रमं गच्छेन्नान्यथा मत्परश्चरेत् गृहार्थी सदृशीं भार्याम् उद्वहेद जुगुप्सतां यवीयसीं तु वयसा तां सवर्णामनुक्रमात् यज्ञाध्ययनदानानि सर्वेषां च दुजन्मनां प्रतिग्रहोऽध्यापनं च ब्राह्मणस्यैव याजनं प्रतिग्रहं मन्यमानस्तपस्तेजो येन सोनदम् अन्याभ्यामेव जीवेते शैले शिलेर्वादोषदृक्तयोः ब्राह्मणस्य हि देहोऽयं क्षुद्रकामायनेष्वते कृच्छ्राय तपसेभ्येह प्रेत्यानन्तसुखाय च श्लोच वृत्त्या परितुष्टचित्तो धर्मं महान्तं व्रजं जुषाण मय्यर्पितात्मा गृहे एव तिष्ठन्नतिप्रसक्तः समुपेति शान्तिं समुद्धरन्ति ये विप्रं सीदन्तं मत्परायणं तानोद्दृश्य नजरादपद्भयो नौरिवाणवात् सर्वा समुद्धरेद्राजा पितृभ्यपसनात् प्रजा आत्मानमात्मनाधीरो यथा गजपतिर्गजान् एवं विधो नरपतेर्विमानेनार्कवर्चसा विधूयेह शुभं कृत्स्नमिन्द्रेण सह मोदते सीदन् विप्रो वणिकृत्वा पण्येरेवापदं चरेत् खड्गेन वा पदाक्रान्तो न स्वभृत्या कथञ्चन वैश्यभृत्या तु राजन्यो जीवन् मृगयापदि चरेद्वा विप्ररूपेण न स्वभृत्या कथञ्चन शूद्रभृत्यं भजेद्वैश्य शूद्रः कारुकटक्रिया कृच्छान्मूत्रो न गर्भेण वृत्तिं लिप्सेत कर्मणा वेदाध्याय सुधा स्वाहा वल्यन्याध्यैर्यथोदयं देवर्षिपितृभूतानि मद्रूपाण्यन्वहं यजेत् यदृच्छयोपपन्नेन शुक्लेनोपार्जितेन वा धनेनापीडयन् भृत्वान्यायेनैवाहिरेत्कृतन् कुटुम्बेषु न सज्जेत न प्रमाद्येत कुटुम्बपि विपश्चिन्न स्वरं पश्येददृष्टमपि दृष्टवात् पुत्रदाराप्तबन्धूनां सङ्गमः पान्थसङ्गमः अनुदेहं वियन्त्येते स्वप्नो निद्रानुगो यथा इत्थं परिमिषन्मुक्तो गृहेष्वतिथिवद्वसन् न गृहेरनुबध्येत निर्ममो निरहङ्कृतः कर्मविगृहमेधीये हृष्टा मामेव भक्तिमान् तिष्ठेद्वनं वोपविशेत् प्रजावान् वा परिव्रजेत् यस्त्वाशक्तमधिर्गेः पुत्रवित्तेषणातुराः स्त्रैण कृपणधीर्मूढो ममाहमिति वद्यते अहो मे पितरो वृद्धो भार्या बालात्मजात्मजा अनाथा मामृते दीना कथं जीवन्ति दुःखिता एवं गृहाशयक्षिप्तहृदयो मूढधीर्यम् आतृप्तास्ताननुध्यायन् मृतोन्धं विशते परं जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तदशोऽध्याय श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ अष्टादशोऽध्याय श्रीभगवानुवाच वनं विविक्ष्य पुत्रेषु भार्यां निश्च सहैव वा वन एव वशेषान्तस्तृतीयं भागमायुष कन्दमूलफलैर्वन्यैर्मेध्यैर्वृत्तिं प्रकल्पयेत् वसीतबलकलम्बासस्तृणपर्णाजनानि च केशरोमनखस्मस्रो मलानि बिभ्रियादतः न धावेदप्सुमज्जेत त्रिकालं स्तण्डिलेशयः ग्रीष्मे तप्येत पञ्चाग्रीन् वर्षाश्वासारषाड्जले आकण्ठ्यमग्नः शुशिरे एवं वृत्तस्तपश्चरेत् अग्निपक्वं समाश्नीयात् कालपक्वमथापि वा औलखलास्मकुट्टो वा दन्तु लोखुल एव वा स्वयं सञ्जनयात् सर्वम् आत्मनो वृत्तिकारणं देशकालबलाभिज्ञो नातदीतान्यदारतं वन्यैश्चरुपरोडाशे निर्वभेदकालचोदितान् न तु स्रोतेन पशुना मां यजेत् वनाश्रमे अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् चातुर्मास्यानि च पुनैरात्मा तानि च नैगमैः एवं चीर्णेन तपसा मुनिर्धर्मनुसन्ततः मां तपोमयमाराध्य ऋषिलोकादुपैति मां यस्त्वेतत्कृच्छतश्चीर्णं तपो निःश्रेयसं महत् कामयाल्पीयसे युञ्जात् बालिसः कोपरस्ततः यदा सोनियमे कल्पो जरया जातवेपथु आत्मन्यग्नीन् समारोप्य मच्चत्तोऽग्निं समाविशेत् यदा कर्म विपर्केषु लोकेषु निर्यात्मसु विरागो जायते सम्यक् निस्ताङ्घ्रिः प्रव्रजेत् ततः इष्ट्वा यथोपदेशं मां दत्त्वा सर्वस्वमृत्युजे अग्नीन् स्वप्राण आवेश्य निरपेक्ष प्रव्रजेत् बिभ्रश्यवे संन्यसतो देवादारादिरूपिणः विघ्नान् कुर्वन्त्यं यस्मान् आक्रम्य समुदयात् परम् बिभ्रियाच्चिन्मनिर्वास कोऽपि नाच्छादनं परं त्यक्तं न दण्डपात्राभ्याम् अन्यत् किञ्चिदनावधि दृष्टपूतं न्यसेत्पादं वस्त्रपूतं पिबेज्ज्वलं सत्यपूतां वदेद्वाचं मनःपूतं समाचरेत् मौनानिहानिलायाम दण्ड्वा वाग्देहचेतसां न युवेतयस्य सन्ध्यज्ञ वेणुर्भिन्न भवेत् यदि भिक्षां चतुर्षु वर्णेषु बिगर्यानपर्जयश्चरेत् सप्ताकारान् संक्लिप्तास्तस्य लब्धेन तावता बहिर्जलाशयं गत्वा तत्रोपस्पृश्य वाग्यतः विभज्यपाविदं शेषं भञ्जाता शेषमारदम् एकश्चरेन् महीमेतां निस्सङ्गः संयतेन्द्रियः आत्मक्रीडा आत्मरता आत्मवान् समदर्शन विविक्तक्षेमशरणो मद्भाविमलाशय आत्मानं चिन्तयेदेकम् अभेदेन मया मुनिः आन्वीक्षेतात्मनो बन्धं मोक्षं च ज्ञाननिष्ठया बन्ध इन्द्रियविक्षेपो मोक्ष येषां च संयमः तस्मान्नियम्य षड्वर्गं मद्भावेन चरेन्मुनिः विरक्तक्षुल्लकामेभ्यो लब्ध्वात्मनि सुखं सहत् पुरग्राम व्रजांसार्थान् भिक्षार्थं प्रविशंश्चरेत् पुण्यदेशचरित्शैले वनाश्रमवतीं महीं बाणप्रस्थसमपदेष्वभीक्ष्णं वेक्षमाचरेत् संसद्यत्याश्रसम्मोहः शुद्धसत्त्वशलान्धसा नैतद्वस्तुतया पश्ये दृश्यमानं विनश्यति असक्तचित्तो विरमेदेहामत्र चिकीर्षताम् यदेतदात्मनि जगन्मनोवाक्प्राणसंहृतं सर्वं मायति तर्केण स्वस्थस्त्यक्ता न तत्स्मरेत् ज्ञाननिष्ठो विरक्तो वा मदभक्तो वा नपेक्षकः स लिङ्गानाश्रमास्त्यक्त्या चरेदविधिगोचरः बुधो बालकवत् क्रीडेत् कृशलो जडवच्चरेत् बदेत् उन्मत्तवद्विद्वान् गोचर्यां नैगमेश्चरेत् वेदवादरतो नश्यान्नपाखण्डी न हेतुकः शुष्कवादविवादे च कञ्चित् वृक्षं समाश्रयेत् नोद्विजेज्जनाद्धीरो जनं चोद्वेजयन्नतो अतिवादांस्त दीक्षेत नावमन्येत कञ्चन देहमुद्दिश्य पशुवद्वैरं कुर्यान्न केनचेत् एक एव परो ह्यात्मा भूतेष्वात्मन्यवस्थितः यथेन्दुरदपात्रेषु भूतान्येकात्मकानि च अलब्ध्वानवशीदेत काले कालेशनं क्वचित् लब्ध्वानयस्य धृतमानुभयं दैवतन्त्रतम् आहारार्थां समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते यदृच्छयोपपन्नानाम् अद्य श्रेष्ठमतापरं तथा वासस्तथा शय्यां प्राप्तं भजेन्मुनिः शौचम् आचमनं स्नानं न तु चोदनयाचरेत् अन्याश्रयमद्यानि यथाहं लीलयेश्वर न हि तस्य विकल्पाख्या या च मद्वीक्षया हता आदेहान्तात् क्वचिद्घ्यातिस्ततः सम्पद्यते मया दुःखोदर्केषु कामेषु जातनिर्वेद आत्मवान् अजज्ञासतमद्धर्मो गुरुं मुनिमुपाव्रजेत् तावत् परिचरेद्भक्तः श्रद्धावाननसूयकः यावत् ब्रह्मविजानीयान् मामेव गुरुमादृतः यस्त्वसंयतषड्वर्गः प्रचण्डेन्द्रियसारथि ज्ञानवैराग्यरहितः श्रीदण्डमुपजीवति सुरानात्मानमात्मस्थ्यं निहनुते मां च धर्मः आवेपक्वकषायोऽस्मादमय
पाशायोस्माद् अमस्माच्च विहीयते भिक्षुर्धर्मसमोहिंसां तप ईक्षावनौकसः गृहिणो भूतरक्षेज्या द्विजस्याचार्यसेवनं ब्रह्मचर्यं तपः शौचं सन्तोषो भूतसौहृदं गृहस्थस्यापृतो गन्तु सर्वेषां मदुपासनम् इति मां यस्वधर्मेण भजन् नित्यमनन्यभाक् सर्वभूतेषु मद्भावो मद्भक्तिं बन्धते दृढां भक्त्योद्भवानपायन्या सर्वलोकमहेश्वरं सर्वोत्पत्त्यप्ययं ब्रह्म कारणमुपयाति स यदि स्वधर्मनिर्णक्तः सत्त्वो निर्यातमद्गतिः ज्ञानविज्ञानसम्पन्नो न चिरात् सम्पयति मां वर्णाश्रमपदं धर्म एष आचारलक्षणः। स एव मद्भक्तियुक्तो निःश्रेयसकरं परः एतत्ते विहितं साधो भवान् यत् पृच्छति यच्छ मां यथा स्वधर्मसंयुक्तो भक्तो मां समयात् परं। जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे-अष्टादशोऽध्यायः। श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओ अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। एकोनविंशोऽध्यायः। श्रीभगवानुवाच यो विद्याश्रुतसम्पन्न आत्मवान्नानुमानिकः मायामात्रमिदं ज्ञात्वा ज्ञानं च मयि सन्न्यसेत्। ज्ञानिनस्त्वहमेवेष्ट स्वार्थो हेतुश्च सम्मतः स्वर्गश्चैवापवर्गश्च नान्योऽर्थो मद्रते प्रियः। ज्ञानविज्ञानसंसिद्धा पदं श्रेष्ठमिदुर्मम ज्ञानो प्रियतमो ते ज्ञानेनासो बिभर्ति मां तपस्तीर्थं जपोदानं पवित्राणि इतराणि च नालं कुर्वन्ति तां सिद्धिं यज्ञानकलया कृता। तस्मात् ज्ञानेन सहितं ज्ञात्वा स्वात्मानमुद्भव ज्ञानविज्ञानसम्पन्नो भज मां भक्तिभावितः। ज्ञानविज्ञानयज्ञेन मामिष्ट्वात्मानमात्मनि सर्वयज्ञपतिं मां वै संसिद्धिमुनियोगमन्। त्वय्योऽध्यवाश्रयति यस्त्रिविधो विकार मायान्तरापतिनाद्यपवर्गयोर्यज्जन्मादयोश्रियदमि तपतश्च किं सुराद्यन्तयोर्यदसदोऽस्ति तदेव मध्ये। उद्धवाच ज्ञानं विशुद्धं विपुलं तथैव वैराग्यविज्ञानयुतं पुराणम् आख्याहि विश्वेश्वरविश्वमूर्ते तद्भक्तियोगं च बृहद्ब्रह्मज्ञं तापत्रयेणाविहतस्य घोरे सन्त्यप्यमानस्य भवाध्वनीश पश्यामि नान्यत् शरणं तवाङ्घ्रि द्वन्द्वादपत्रादमृताभिवर्षादष्टं जनम् सम्पतितं बिलेऽस्मिन् कालाहिनाक्षद्रसघोरदर्शं समुद्धरेणं कृपयापवर्गे वचो विरासञ्च महानुभाव। श्रीभगवानुवाच इत्थमेतत्पुराराजा भीष्मं धर्मव्रताम्बरम् अजातशत्रुपप्रच्छ सर्वेषां नो न शृण्वतां निवृत्ते भारते युद्धे स्वहन् निधनविफल श्रुत्वा धर्मान् भवन् पश्चान् मोक्षधर्मान् पृच्छत तानहं ते विधास्यामि देवव्रतमकाश्रुतान्। ज्ञानवैराग्यविज्ञानश्रद्धा भक्तपरिङ्गतान् न वैकादशपञ्चत्रीन् भावान् भूतेषु येन वै ऐक्षेदाथैकमप्येषु तज्ज्ञानं मम निश्चितम् एतदेव विज्ञानं न तथैकेन येन तत् स्थित्युत्पत्त्यप्यान् पश्येत् भावानां त्रिगुणात्मकाम् आदावन्ते च मध्ये च सृज्यात् सृज्यं यदन्वयात् पुनस्त्यत्प्रतिसङ्ग्रामे यच्च शेतदेव सा श्रुतिः प्रत्यक्षमेतैह्यमनुमानं चतुष्टयं प्रमाणेष्वनवस्थानात् विकल्पात् स विरज्यते कर्मणां परिणामत्वादाविरेञ्चादमङ्गलं विपश्चिन्नश्वरं पश्येददृष्टमपि दृष्टवद्भक्तियोगपरेभोक्तप्रियमाणाय तेन घ पुनश्च कथयिष्यामि मद्भक्ते कारणं परं श्रद्धामृतकथायां मे शश्वन्मदनकीर्तनं परनिष्ठा च पूजायां स्तुतिभिस्तवनं मम आदरः परिचर्यायां सर्वाङ्गैरभिवन्दनं मद्भक्तपूजाभ्यधिका सर्वभूतेषु मन्मतिः मदर्थे स्वङ्गचेष्टा च भजसा मद्गुणैरवणं मय्यर्पणं च मनसः सर्वकामविवर्जनं मदर्थेऽर्थपरित्यागो भोगस्य च सुखस्य च इष्टं दत्तं हतं जप्तं मदर्थं यद्व्रतं तपः एवं धर्ममनुष्याणाम् उद्धवात्मनिवेदनां मयि सञ्जायते भक्तिः कोऽन्योऽर्थोऽस्यावशिष्यते यदात्मन्यर्पितं चित्तं शान्तं सत्त्वोपरिङ्गतं धर्मं ज्ञानं सर्ववैराग्यमैश्वर्यं चाभिपद्यते यदर्पितं तद्विकल्पे इन्द्रियै परिधावति रजस्वलं चासन्निष्टं चित्रं बुद्धि विपर्ययं धर्मो मद्भक्तिकृता प्रोक्तो ज्ञानं चैकात्मदर्शनं गुणेश्वसङ्गवैराग्यम् ऐश्वर्यं चाणिमादयः। उद्धवाच यमः कतिविधः प्रोक्तो नियमो वारिकर्षण कसम को दम कृष्ण कातिदीक्षाति प्रभो किं दानः किं तपः शौर्यं किं सत्यमृतमुच्यते कस्त्यागः किं धनं चेष्टं को यज्ञः का च दक्षिणा पुंसः किंचिद्बलं श्रीमन् भगो लाभश्च केशव का विद्वारि पराकाश्री किं सुखं दुःखमेव च क पण्डितः कश्च मूर्खः क पन्था उत्पतयश्च क सर्गो नरको क्वस्वित् को बन्धुरुत किं गृहम्।
क आढ्य को दरिद्रो वा कृपण क ईश्वर एतान् प्रश्नान् मम ब्रूहि विपरीतांश्च सत्पदे। श्रीभगवानुवाच अहिंसा सत्यम स्थेयम् असंगोयीरसञ्चय आस्तिक्यं ब्रह्मचर्यं च मौनं स्थैर्यं क्षमाभयं शौचं जपस्तपो ह्योमो श्रद्धा तथ्यं मदर्चनं तीर्थाटनं प्रार्थेह दुष्टिराचार्यसेवनम् एते यमास नियमा उभयोर्द्वादश स्मृता पुंसामुपासदस्तात् यथा कामं दुहन्ति शमो मन्निष्ठता बुद्धिर्दम इन्द्रियसंयम तितिक्षा दुःखसंमर्शो जिह्योपस्थजो धृते दण्डन्यास परं दानं कामत्यागस्तपस्मृतं विश्वभावविजय शौर्यं सत्यं च समदर्शनं हृदं च सुनृता वाणी कविभिः परिकीर्तिता कर्म स्वसङ्गमः शौचं त्यागः सन्न्यास उच्यते धर्म इष्टं धनं नृणां यज्ञोऽयं भगवत्तमः दक्षिणाज्ञानसन्देशः प्राणायामः परं बलं भगो मे ऐश्वरो भावो लाभो मद्भक्तिरुत्तमा विद्यात्मनिबधावादो जुगुप्सा वीर्यकर्मसु श्रीगुणानैरपेक्षाद्या सुखं दुःखसुखात्यथा दुःखकामसुखापेक्षा पण्डितो बन्धमोक्षवेत् मूर्खो देहाद्यहं बुद्धिपन्थामन्यगमस्मृता उत्पथश्चित्तविक्षेप स्वर्ग सत्यगुणोदयः नरकस्तमन्नाहो बन्धुर्गुरुरहं सखे गृहं शरीरं मानुष्यं गुणाढ्यो याढ्योच्यते दरिद्रो यस्त्वसन्तुष्टः कृपणो योजितेन्द्रियः गुणेषु सक्तधीरीशो गुणसङ्गोऽपिपर्ययः एत उद्धवते प्रश्ना सर्वे साधु निरापिता किं व्रणितेन बहुना लक्षणं गुणदोषयो गुणदोषदृशेदोष गुणस्तुभयवर्जित जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे एकोनविंशोऽध्यायः। श्री राधा कृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। अथ विंशोऽध्याय उद्धवोवाच विदिश्य प्रतिषेधश्च निगमो ईश्वरस्य ते अवेक्षतेरविन्दाक्ष गुणं दोषं च कर्मणां वर्णासं विकल्पं च प्रतिलोमानुलोमजं द्रव्यदेशभयकालान् स्वर्गं नरकमेव च गुणदोषावदादृष्टिमन्तरेण वचस्तव निःश्रेयसं गतं नृणां निषेधविधिलक्षणं पितृदेव मनुष्याणां वेदश्चक्षुस्त्वेश्वर श्रेयस्त्वनुपलब्धेर्थे साध्यसाधनयोरपि गुणदोषावदादृष्टिर्निर्गमात्तेन हि स्वतः निगमेनापवादश्च विधायाति ब्रह्म। श्रीभगवानुवाच योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदत्सया ज्ञानं कर्म च भक्तिश्च नोपायोन्योऽस्ति कुत्रचित् निर्विण्णानां ज्ञानयोगो न्यासिनामिह कर्मसु तेषु निर्विण्णचित्तानां कर्मयोगस्तु कामिनां यदृच्छया मत्कथादौ जातश्रद्धस्तु यः पुमान् स न निर्विण्णातिसक्तो भक्तियोगस्य सिद्ध्यता तावत् कर्माणि कुर्वीत न निर्विद्येत यावता मत्कथाश्रवणादौ वा श्रद्धा यावन्न जायते स्वधर्मस्थो यजन्नज्ञैरानीशः काम उद्भव न याति स्वर्गनरको यद्यन्यन्य समाचरेत् अस्मिन् लोके वर्तमानः स्वधर्मस्थो नघ शुचि ज्ञानं विशुद्धिमाप्नोति मद्भक्तिं वा यदृच्छया स्वर्गिणोऽप्येतमिच्छन्ति लोकं निरेणस्तथा साधकं ज्ञानभक्तिभ्याम् अभयं तत्साधकं न नरः स्वर्गतिं काङ्क्षेन् नारकीं वा विचक्षणा नेमं लोकं च काङ्क्षेत देहावेशात् प्रमाद्यति एतद्विद्वान् पुरा मृत्योरभवाय घटेत सः अप्रमत्त इदं ज्ञानं मर्त्यमप्यर्थसिद्धिदं सिद्ध्यमानं यमेरेते कृतानीडं वनस्पतिं खगस्वगीतमुत्सृज्य क्षेमं याति लम्पटा अहोरात्रे श्रद्धमानं बुद्ध्यायुर्भयविपदो मुक्तसङ्गः परं बद्ध्वा निरीह उपशाम्यति निर्देहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारं मयानुकूलेन नभस्वते ऋतं पुमान् भवाब्धिं न तरे स आत्मः यदारम्भेषु निर्विण्णो विरक्तः संयतेन्द्रियाभ्यासेनात्मनो योगी धारयेदचलं मनः धार्यमाणं मनो यर्हि भ्राम्यदाश्वनवस्थितम् अतन्द्रितोऽनुरोधेन मार्गेण आत्मवशं नयेत् मनोगतिं स विसृज्य जितप्राणजितेन्द्रिय सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत् एष वै परमो योगो मनसा संग्रहस्मृता हृदयज्ञत्वमन्विच्छन् दम्यस्वेवार्वतो मोहो सांख्येन सर्वभावानां प्रतिलोमानुलोमतः भवाप्यावनोऽध्यायेन मनो यावत् प्रसीदति निर्विण्यश्च विरक्तश्च पुरुषस्योक्तवेदिनः मनस्त्यजति दौरात्मं चिन्तितस्यानुचिन्तया यमादिभिर्योगपथैरान्वेक्षक्या च विद्या ममार्चोपासनाभिर्वा नान्ये योग्यं स्मरेन्मनः यदि कुर्यात् प्रमादेन योगी कर्मविगर्हितं योगेनैव दहेदं हो नान्यत् तत्र कदाचन स्वे स्वेधिकारयानुष्ठा स गुणः परिकीर्तिता कर्मणां जात्यशुद्धानाम् अनेन नियमक्रमः गुणदोषावधानेन संगानां त्याज्यनेच्छया जातश्रद्धो मत्कथासु निर्विण्णः सर्वकर्मसु वेद दुःखात्मकान् कामान् परित्यागेऽप्यनीश्वर ततो भजेत मां प्रीतः श्रद्धालुदृढनिश्चयः जुषमाणश्च तान् कामान् दुःखोदर्काश्च गर्हयान् प्रोक्तेन भक्तियोगेन भजतो मासकृन्मुने कामा हृदय्या नश्यन्ति सर्वे मयि हृदयस्थिते विद्यते हृदयग्रन्थे सज्जन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि मयि दृष्टेऽखिलात्मनि तस्मान्मद्भक्तियुक्तस्य योगिनो वै मदात्मनः न ज्ञानं न च वैराग्यं प्रायः श्रेयो भवेद्यः यत्कर्माभिर्यत्तपसा
ज्ञानवैराग्यतश्च यद् योगेन दानधर्मेण श्रेयोभिरतरैरपि सर्वं मद्भक्तियोगेन मद्भक्तो लभतेञ्जसा स्वर्गापवर्गं वद्धाम कथञ्चित् यदि वाञ्छति न किञ्चित् साधवोधीरा भक्ता योऽकान्तनो ममां वाञ्छन्तपि मया दत्तं कैवल्यमपुनर्भवं नैरपेक्षं परम्प्राहो निःश्रेयसमनल्पकं तस्मान्निराशसो भक्तिनिरपेक्षस्य मे भवेत् न मय्यैकान्तभक्तानां गुणदोषोद्भवा गुणाः साधूनां समचत्तानां बुद्धे परमपेयुषाम् एवमेतान् मया दृष्टानुतिष्ठन्ति मे पथः क्षेमं विन्दन्ति मत्सानं यद्ब्रह्म परमं विदु श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्